ॐ पितृभ्यो नमः। प्रिय भक्तों, पितृपक्ष का समय चल रहा है। आज का यह पावन संदेश उन सभी भक्तों के लिए है जिनके हृदय में अपने पूर्वजों के प्रति कृतज्ञता, श्रद्धा और शुभकामना का भाव है। जब हम अपने पितरों को श्रद्धा पूर्वक स्मरण करते हैं तो हम न केवल अपने पूर्वजों का आशीर्वाद अर्जित करते हैं, बल्कि अपने वर्तमान और भविष्य को भी दिव्यता से आलोकित करते हैं। पितृपक्ष का यह दिव्य समय केवल तर्पण या श्राद्ध का ही नहीं, अपितु अपने पितरों से विनम्रता पूर्वक क्षमा याचना करने, अपने जीवन में शुभ संस्कार, शांति और सकारात्मक ऊर्जा संचित करने का भी अद्भुत अवसर है। जन्म जन्मांतर के छोटे बड़े अपराध, विस्मृत कर्तव्य और अनजाने में हुई भूलें, ये सब पितरों की कृपा और आशीर्वाद से ही शांत होती हैं। पितृ देवताओं से क्षमा याचना करने का सबसे उत्तम साधन है पितृ क्षमा प्रार्थना स्तोत्र। पितृपक्ष के इस पुण्य काल में प्रतिदिन पितृ क्षमा प्रार्थना स्तोत्र के 11 पाठ श्रवण करने अथवा पाठ करने से हम अपने कुल पितृ देवताओं से विनम्र प्रार्थना करते हैं कि वे हमारी जाने अनजाने में हुई छोटी बड़ी गलतियों को क्षमा करें, हमारे घर परिवार के कष्ट दूर करें और हमें शांति, स्वास्थ्य और दिव्य संस्कार प्रदान करें और संपूर्ण परिवार को सुख शांति के साथ मोक्ष के पथ पर अग्रसर करें। तो आइए भक्तों, आज अपने मन को पूर्णतः शांत और श्रद्धामय बनाकर अपने पितृ देवताओं से क्षमा प्रार्थना हेतु पितृ क्षमा प्रार्थना स्तोत्र का पाठ करें, ताकि यह दिव्य ऊर्जा हमारे जीवन और हमारे परिवार के प्रत्येक सदस्य तक पहुंचे और उसका भविष्य उज्जवल और संस्कारित हो। तो सच्ची श्रद्धा और प्रेम से बोलिए, ओम पितृभ्यो नमः। श्री पितृ क्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय सर्वलोकपितामह, भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च, तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्ध व्रत तपो होम दान भोग विवर्जितः, सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः, आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत, तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात्, तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च, प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते, क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम्, आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम्, क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्, यद् कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य संपत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या हि अपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम् क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात् यद् कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता। क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता। सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं ग्रहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः। सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः। आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत। तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात्। तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते। क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम्। आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यत्कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता। क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता। सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं ग्रहक्षेमं च तर्पणात्। संतोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम् क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात् यत्कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः। सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम् क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात् यत्कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम् क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात् यत्कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या हि अपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृतं कृतं पापं तदक्षं मम साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैः नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृतं कृतं पापं तदक्षं मम साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैः नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया। स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञ समन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम् क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात् यत्कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता। सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं ग्रहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम् क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात् यत्कृतं कृतं पापं तदक्षमं साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं ग्रहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्यद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः। श्राद्ध व्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपा कुर्वन्तु नित्यशः। यद् अन्नं यद्धृतं दत्तं यतर्पणमिहाच्युत तत्त्वेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् तत्प्रसादेन मे पितरो क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वन्दतु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्य वंशदेवान् वे लज्जया संस्थितोऽस्म्यहम् क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात् यत्कृतं कृतं पापं तदक्षं मम साधय। आयुषं स्वास्थ्य सम्पत्ति सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवृन्दकैः। तृप्ति ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विग्रहे मोहाश्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यं वाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्ति ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः।